धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे। समवेतायुयुत्सवः समवेतायुयुत्सवः समवेतायुयुत्सवः। मामकाः पाण्डवाश्चैव मामकाः पाण्डवाश्चैव मामकाः पाण्डवाश्चैव। किमकुर्वत सञ्जय किमकुर्वत सञ्जय किमकुर्वत सञ्जय। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः। मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः। मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः। मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः। मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय।